या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। नमस्कार, मैं काबरी कुमारी, सहायक प्राध्यापक साहित्य, जूथालाल संस्कृत महाविद्यालय मझौलिया, पश्चिम चंपारण। आज उपशास्त्री के छात्रों के लिए रघुवंश द्वितीय सर्ग से श्लोक, अन्वय, समास, अनुवाद बताने जा रहे हैं। श्लोक: अस्वादवद्भिः कवलस्त्रीणां कण्डूयनैर्दशनिवारणैश्च अव्याहतैः स्वैर्गतैः स तस्याः सम्राट् समाराधन् तत्परोऽभूत्। अन्वय: सम्राट स अस्वादवद्भिः त्रीणानां कवलैः कण्डूयनैः दशनिवारणैः अव्याहतैः स्वैर्गतैः च तस्याः समाराधन् तत्परः अभूत्। समासः: प्रशस्तः आस्वादः अस्ति येषु आसां वा इति आस्वादवन्तः तैः आस्वादवद्भिः दंशानां निवारणानि दंशनिवारणानि तैः दंशनिवारणैः न व्याहतानि अव्याहतानि तैः अव्याहतैः स्वैरं तथा स्यात् तथा गतानि स्वैर्गतानि तद्वा स्वैरानि च तानि गतानि इति स्वैर्गतानि तैः स्वैर्गतैः समाराधने तत्परः समाराधन् तत्परः। भाषार्थ: वे चक्रवर्ती राजा दिलीप स्वादिष्ट कोमल घास के कौर से, शरीर खुजलाने से, मक्खी मच्छरों के उड़ाने से और बिना रुकावट स्वच्छंद चलने वाली उस नंदिनी की सेवा में संलग्न थे। स्थितामुच्चलितः प्रयातां निषेदुसीमासन्बन्धधीरः जलाभिलाषी जलमाददानां छायेवतां भूपतिरन्वगच्छत्। अन्वय: भूपतिः तां स्थितां स्थितः प्रयाताम् उच्चलितः निषेदुषीम् आसन् बन्धीरः जलम् आददानां जलाभिलाषी सन् छाया इव ताम् अनुगच्छत्। समासः: भूवः पतिः भूपति, आसनस्य बन्धः आसन बन्धः, तत्र धीरः आसन बन्धधीरः, आदत्ते इत्याददाना ताम् आददाना जलं विलासितुं शीलमस्य जलाभिलाषी निस्तादेति निषेदुषी तां निषेदुषीम्।
भाषार्थ राजा दिलीप उस नंदिनी के ठहरने पर ठहरते हुए, चलने पर चलते हुए, बैठने पर बैठते हुए, पानी पीने पर पानी पीते हुए, छाया के समान उसके पीछे पीछे चले। श्लोक सन्यस्तचिह्नामपि राजलक्ष्मीं तेजो विशेषानुमितां दधान आसीदनाविष्कृतदानराजी अंतर्मदावस्था इव द्विपेन्द्रः। अन्वय न्यस्तचिह्नाम् अपि तेजो विशेषानुमितां राजलक्ष्मीं दधानः स अनाविष्कृतदानराजिः अंतर्मदावस्थः द्विपेन्द्र इव आसीत्। समासः न्यस्तानि चिह्नानि यस्याः सा न्यस्तचिह्ना तां न्यस्तचिह्नं राज्ञां लक्ष्मीः राजलक्ष्मीः तां राजलक्ष्मीः तेजसः विशेषः तेजो विशेषः तेन अनुमिता तेजो विशेषणा नुमिता तां तेजो विशेषणा तां तेजो विशेषानुमीतां न आविष्कृता अनाविष्कृता दानस्य राजिः दानराजिः अनाविष्कृता दानराजिः यस्य येन वा स अनाविष्कृतदानराजिः। मदस्य अवस्था मदावस्था अन्तः अंतर्गता मदावस्था यस्य स अंतर्मदावस्था। द्वाभ्यां मुखसुंडाभ्यां पिबन्तीति द्विषां द्वीपानामिन्द्रः द्विपेन्द्रः। भाषार्थ छत्र चमड़ादि चिन्हों से रहित होते हुए भी विशेष तेज से अनुमान की जाने वाली राजलक्ष्मी को धारण करते हुए वे प्रकट रूप से दिखाई पड़ने वाली मध्य रेखा से संयुक्त हाथी के समान मालूम पड़ते थे। श्लोक लता प्रतानोद्ग्रथितैः स केशैर्धिज्य धन्वा विचचार दावम् रक्षापदेशान् मुनिहोमधेनुर्वन्यान्नवीनेष्यनीव दुष्टसत्त्वान्। अन्वय लता प्रतानोद्ग्रथितैः केशैः अधिधज्य धन्वा स मुनिहोमधेनुः रक्षापदेशात् वन्यान् दुष्टसत्त्वान् विनेष्यन् इव दावं विचचार। समासः लतानां प्रताना लता प्रतानाः तहि उद्ग्रथिताः लता प्रतानोद्ग्रथिताः तहि लता प्रतानोद्ग्रथितैः। जयामधिगत मधिज्यम् अधिज्यं धनुर्स्यासौ अधिज्य धन्वा होमार्थं धेनु होमधेनु मुनेः होमधेनुर्मुनि होमधेनु तस्याः मुनि होमधेनोः रक्षाया उपदेशः रक्षापदेशः
तस्मात् रक्षापदेशात् वने भवाः वन्याः तान् वन्यान् विनेष्यतीति विनेष्यं दुष्टाश्च ते सत्त्वाः दुष्टसत्त्वाः तान् दुष्टसत्त्वान्। भाषार्थ, लता तंतुओं से गुथे हुए केस वाले प्रत्यक्ष चढ़े हुए धनुष को धारण किए वे राजा दिलीप वशिष्ठ ऋषि की धेनु की रक्षा के बहाने जंगली दुष्ट जीवों को मानो शिक्षा देते हुए वन में विचरने लगे। धन्यवाद।